न भूमिर्न तोयन्न तेजो न वायुः न खन्नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। प्रायः केषाञ्चित् शंका वर्तते, अस्माभिः वेदान्ते चैतन्यं दृश्यं न भवति, चैतन्यं विषयो न भवति इति श्रुतम्। किन्तु अस्मिन् ग्रन्थे अस्माभिर्दृश्यते चैतन्यम् एव प्रमाणस्य विषयः इति। एवं विरोधः प्रतीयते। चैतन्यम् एव प्रमायाः विषयः भवति इति। यदि चैतन्यं दृश्यमेव भवति न भवति तर्हि चैतन्यं प्रमाणविषयत्वं चैतन्ये कथं भवति इति कस्यचित् शंका वर्तते। तत्र अस्माभिरेवम् अवगन्तव्यं, वेदान्ते यदा चैतन्यं दृश्यं न भवति इत्युच्यते तदा चैतन्यस्य चिद्विषयत्वम् एव व्यावर्त्यते। चैतन्यं चैतन्यस्य विषयो न भवति इत्यर्थः। किन्तु चैतन्यं प्रमाणस्य विषयः भवति इत्येव अस्माभिरङ्गीक्रियते। चैतन्यं प्रमाणविषयं वा प्रमाविषयं वा भवति, प्रमाविषयो वा प्रमाणविषयो वा भवति इत्येव वेदान्तिभिरङ्गीक्रियते। तस्मादेव ब्रह्मणि वृत्तिव्याप्यत्वं वर्तते, फलव्याप्यत्वं नास्ति इत्यस्माभिरुच्यते। ब्रह्मणि वृत्तिव्याप्यत्वम् अस्ति इत्यस्य कोऽभिप्रायः? प्रमाविषयत्वम् अस्ति इति। वृत्तिव्याप्तिर्नाम प्रमायाः विषयो भवति ब्रह्म चैतन्यम्। किन्तु फलव्याप्यत्वं नास्ति इत्यस्य कोऽभिप्रायः? चैतन्यस्य विषयत्वं नास्ति इति। एवं शंका परिहृता इति मन्ये। इदानीम् अग्रे पश्यामः। इदानीं मानमेयादि प्रतिकर्म व्यवस्था उपपाद्यते। तदर्थं पूर्वं ग्रंथकृद्भिः अविद्या परिच्छिन्ना अप्यविद्या अपरिच्छिन्नं चैतन्यम् आवृणोति इत्येतद् दृष्टान्तेन उपपादितम्। अपि च आवरणे प्रमाणमपि वर्तते इत्येतत् प्रदर्शितम्। अधिष्ठानावरणमन्तरेण विक्षेपानुपपत्तेश्च ब्रह्मणि आवरणं वर्तते इत्यत्र किं प्रमाणम्? आवरणम् अन्तरेण विक्षेपः नोपपद्यते। यदि विक्षेपः अस्ति तर्हि अर्थापत्या आवरणम् अस्ति इत्येतद् अवगम्यते। यदि
रज्जौ सर्पारोपः भवति, सः रज्जौ प्रतीयमानः सर्पः रज्जोः आवरणं विना नोपपद्यते। तस्मात् रज्जौ आवरणं वर्तते इत्येतत् अवगम्यते। तथैव जगद्रूपः अयं विक्षेपः आवरणं विना न भवितुमर्हति, तस्मात् आवरणं वर्तते इत्यत्र विक्षेपस्य सत्त्वम् आवरणस्य सत्त्वे प्रमाणं भवति। ततः सा, इदानीम् अग्रे पठामः, ततः सा पूर्वपूर्वसंस्कारजीवकर्म प्रयुक्ता सती निखिलजगदाकारेण परिणमते। ततः ततः इत्युक्ते सर्वगतावरणात्, यस्मात् अविद्या सर्वगतं ब्रह्म आवृणोति, ततः तस्मात् हेतोः सा अविद्या एव, या अविद्या ब्रह्म आवृणोति, या माया ब्रह्म आवृणोति, सैव माया पूर्वपूर्वसंस्कार जीवकर्म प्रयुक्ता सती। अत्र सृष्टौ जगत्सर्जने अविद्यायाः नाम मायायाः किंचित् सहकारी साधनं वर्तते। केनचित् साधनेन कयाचित् सामग्र्या अविद्या सहकृता भवति। तत् सहकारी साधनं किम् इत्येतदुच्यते। एकं सहकारी कारणं पूर्वपूर्वसंस्कारः। इदानीं या सृष्टिर्वर्तते एतस्याः पूर्वं काचित् सृष्टिरासीत्। सा सृष्टिः यदा प्रलीयते, पूर्वा सृष्टिः यदा प्रलीना अभूत्, तदा तस्याः सृष्टेः संस्कारः मायायां तिष्ठति। यथा अस्माभिः जाग्रत् समये यद् अनुभूयते तस्य संस्कारः अस्माकं कारणशरीरे तिष्ठति, सुषुप्त्यवस्थायामपि सूक्ष्मरूपेण तिष्ठति। तस्मादेव वयम् अग्रिमे दिने स्मरामः, यदा पुनरपि जागृदवस्थायां प्रत्यागच्छामः तदा वयं पूर्वं यदस्माभिरनुभूतं तदेव स्मरामः। तत्र हेतुः पूर्वस्याः जागृदवस्थायाः संस्काराः। तथैव प्रलयसमये पूर्वसृष्टेः संस्कारः मायायां तिष्ठति। सः एव संस्कारः सर्वेषां वस्तूनां, सर्वेषां नामरूपाणां संस्कारः यः मायायां तिष्ठति, सः एव संस्कारः अग्रिमायाः सृष्टेः सहकारी साधनं भवति। नाम माया कथं सृजति इत्युक्ते पूर्वसंस्कार सजातीयम् एव, पूर्वसृष्टि सजातीयम् एव प्रपञ्चं संस्कारवशात् सृजति। यथा कस्यचित् मनुष्यस्य शरीरं कथं भवति इत्येतस्य संस्कारः पूर्वसृष्टिवशात् अविद्यायां तिष्ठति, मायायां तिष्ठति।
तदनुरूपम् एव अस्यामपि सृष्टौ शरीरं सृजति। एवं पूर्वसृष्टि संस्कारः उत्तरसृष्टेः हेतुर्भवति, सहकारी साधनं भवति। एवं अन्यदपि किञ्चित् सहकारी अपेक्षते। जीवकर्म, जीवानां ये कर्माणि सन्ति तानि कर्माणि एव सृष्टौ सहकारी साधनानि भवन्ति। नाम या सृष्टिः इदानीम् आरभ्यते तत् अस्माकं कर्मापेक्षया भवति, अस्माकं कर्मानुरूपं भवति इत्यभिप्रायः। अत्र व्याख्यातारः वदन्ति अत्र संस्कारशब्देन कार्यसूक्ष्मावस्था इत्यर्थः। कार्याणां सूक्ष्मावस्था एव संस्कारः इत्युच्यते। नाम पूर्वसृष्टौ यानि कार्याणि आसन् तान्येव प्रलये सूक्ष्मरूपेण तिष्ठन्ति, तान्येव भूयोऽपि आविर्भवन्ति इत्यभिप्रायः। अनेन वैचित्र्योपपत्तिः सूचिता। पूर्वसृष्टेः ये संस्काराः सन्ति ते एव इदानीन्तनसृष्टौ वैचित्र्यस्य हेतवः भवन्ति। अस्यां सृष्टौ यद् वैचित्र्यमस्माभिरनुभूयते, वैचित्र्यं नाम भेदः, सर्वे एकरूपेण न भवन्ति। अस्यां सृष्टौ सर्वम् एकरूपेण न तिष्ठति। क्वचित् पर्वतो वर्तते, क्वचित् नदी वर्तते, क्वचित् निम्नप्रदेशो वर्तते। एवं वैचित्र्यं कथं सृज्यते इति चेत् पूर्वसंस्कारापेक्षया अस्यां सृष्टौ वैचित्र्यं सृज्यते। नाम सृष्टेः यत् वैचित्र्यं वर्तते तत्र हेतुः पूर्वसंस्कारः। यथा पूर्वस्यां सृष्टौ वैचित्र्यमासीत् तथैव अस्यामपि सृष्टौ वैचित्र्यं वर्तते इति पूर्वसृष्टेः संस्कारः वैचित्र्यस्य हेतुर्भवति। इदानीं जीवकर्म किं करोति इति चेत्, जीवकर्म इत्युक्ते जीवादृष्टं, जीवानां यानि अदृष्टानि सन्ति कर्माणि सन्ति तान्येव सृष्टौ सहकारी साधनान्तरं भवति, सहकारी कारणान्तरं भवन्ति। अनेन पौर्वापर्यक्रमस्य उपपत्तिः सूचिता। अनेन नाम जीवकर्म सृष्टौ यत् पौर्वापर्यं वर्तते तस्य निर्णायकं भवति। कदा किं स्रष्टव्यं, कदा कस्य किं शरीरं केन प्राप्तव्यम् इत्येतत् सर्वम् इत्येतस्य हेतुः अस्माकं कर्म भवति इत्यतः पौर्वापर्यक्रमः जीवकर्म निर्णीते। पौर्वापर्यक्रमस्य हेतुः प्रयोजकं जीवकर्म भवति। नाम अत्र अस्यां सृष्टौ यत्सर्वं स्रष्टव्यं तत् संस्काररूपेण मायायां तिष्ठति, किन्तु सर्वम् एकदा एव न सृज्यते। अस्यां सृष्टौ यत् स्रष्टव्यं तत् सर्वं सकृदेव न सृज्यते। सकृदेव सृज्यते चेत्
सर्वेषामपि जन्म सृष्टेः आदौ एव भवेत्, किन्तु तथा न भवति। कश्चन किञ्चित् शरीरम् अस्माकं सृष्टेः आदौ भवति, ततः परम् अन्यत् शरीरं प्राप्नुमः, तस्मात् परम् अन्यत् शरीरं प्राप्नुमः, अन्ये अन्यान् च भोगान् प्राप्नुमः। एवं पौर्वापर्यं भवति। अस्य इदं पौर्वापर्यम् अस्य हेतुः कः इति चेत् अस्माकं कर्माणि एव भवन्ति। कर्मापेक्षया एव पौर्वापर्यं भवति, सृष्टौ पौर्वापर्यं भवति इत्यर्थः। सति निखिल जगदाकारेण परिणमते सा अविद्या एव। निखिल जगदाकारेण परिणमते, अविद्यायाः परिणामः एव अयम् इदं जगत्। इदं सर्वं जगत् अविद्यायाः परिणामः। अविद्या एव अस्य जगतः परिणाम्योपादानकारणम्। अविद्या इत्युक्ते माया। सा च स्वगतचिदाभासद्वारा चित्तादात्म्यापन्ना इति। तत्कार्यम् अपि सर्वम् आभासद्वारा चिदनुस्यूतम् एव। सा नाम अविद्या। अविद्या स्वगतचिदाभासद्वारा चित्तादात्म्यापन्ना। अविद्यायां चिदाभासः वर्तते। अविद्या चिदाश्रिता भवति। अविद्यायाः आश्रयः कः? चैतन्यम्। यदा अविद्या चैतन्यम् आश्रिता तिष्ठति तदा अविद्यायां चिदाभासः भवति। चैतन्यस्य प्रतिबिम्बः अविद्यायां भवति। तस्मात् अविद्यायाः तदा किं भवति इति चेत् अविद्यायाः चिदाभासस्य च तादात्म्यं भवति। प्रथमतः अविद्यायां चैतन्यं प्रतिबिम्बति, नाम अविद्यायां चिदाभासो भवति। तदा अविद्यायाः चिदाभासस्य च तादात्म्यं भवति। अपि च चैतन्यस्य चिदाभासस्य च तादात्म्यं भवति। अत्र तादात्म्यद्वयं भवति। प्रथमतः चिदाभासस्य अविद्यायाः तादात्म्यम् एकं तादात्म्यम्, अपरं तादात्म्यं चिदाभासस्य चैतन्यस्य च, नाम प्रतिबिम्बस्य चैतन्यस्य बिम्बचैतन्यस्य च तादात्म्यं भवति। एवं तादात्म्यद्वयं यदा तादात्म्यद्वयं भवति तर्हि किं भवति? परम्परया अविद्यायाः चैतन्यस्य च तादात्म्यं भवति। साक्षात् अविद्यायाः चैतन्येन तादात्म्यं न भवति। साक्षात् अविद्यायाः तादात्म्यं चिदाभासेन सह भवति। साक्षात् चिदाभासस्य तादात्म्यं चैतन्येन सह भवति। एवं कृत्वा परम्परया चैतन्यस्य च अविद्यायाश्च तादात्म्यम् अपि उपपादितं भवति। तस्मादुच्यते
चिदाभास द्वारा स्वगत चिदाभास द्वारा नाम अविद्यायां यः चिदाभासस्तिष्ठति तच्चिदाभास द्वारा चित्तादात्म्यापन्ना अविद्या चैतन्येन परंपरया तादात्म्यापन्ना भवति। तस्मात् अविद्या चैतन्येन तादात्म्यापन्ना वर्तते। यदि अविद्या चैतन्येन तादात्म्यापन्ना वर्तते तर्हि अविद्या कार्यम् अपि चैतन्येन तादात्म्यापन्नम् एव भवेत्। यदि कारणं चैतन्येन तादात्म्यापन्नं तर्हि कार्यम् अपि चैतन्येन तादात्म्यापन्नम् एव भवेत्। तत्कार्यम् अपि सर्वम् अविद्याकार्यं नाम सर्वं जगत् आभासद्वारा सर्वस्मिन्नपि चिदाभासः वर्तते। नाम अविद्यागतः चिदाभासः सर्वत्रास्ति इत्यर्थः। आभासद्वारा नाम परंपरया सर्वम् अपि चित् अनुस्यूतम् एव, सर्वम् अपि चित् तादात्म्यापन्नम् एव, सर्वस्मिन्नपि चैतन्यं वर्तते, अनुस्यूतं वर्तते चैतन्यं सर्वत्र। तथा च चैतन्यस्य दीपवत् स्वसंबद्ध सर्वावभासकत्वात् जगदुपादान चैतन्यं प्रमाणापेक्षाम् अंतरेणैव सर्वदा सर्वं भासयत् सर्वज्ञं भवति। तथा च तस्मात् चैतन्यस्य दीपवत् सर्वसंबद्ध स्वसंबद्ध सर्वावभासकत्वात् यथा दीपः स्वसंबद्धं सर्वम् अवभासयति तथैव चैतन्यस्यापि अयं स्वभावः यत् स्वसंबद्धं सर्वमपि चैतन्यं भासयति। यच्चैतन्येन संबद्धं तत्सर्वम् अपि चैतन्येन भास्यते। तस्मात् यज्जगदुपादान चैतन्यं वर्तते, जगदुपादानं चैतन्यं नाम ईश्वर चैतन्यं। जगदुपादानभूतं नाम अत्र जगदुपादानम् इत्युक्ते जगद्विवर्तम् इत्यर्थः। नाम जगतः विवर्तोपादानकारणं, जगतः परिणाम्योपादानकारणम् अविद्या माया, विवर्तोपादानकारणं चैतन्यं। जगदुपादान चैतन्यं नाम ईश्वर चैतन्यं प्रमाणापेक्षाम् अंतरेणैव, तत्र प्रमाणापेक्षा नास्ति। ईश्वरस्य ज्ञाने प्रमाणापेक्षा नास्ति। कुतः? तत्सर्वेण सह संबद्धं वर्तते। जगदुपादानभूतं चैतन्यं सर्वेण कार्येण सह संबद्धं वर्तते। तस्मात् प्रमाणापेक्षाम् अंतरेणैव, प्रमाणापेक्षां विना एव सर्वदा सर्वं भासयत्, सर्वदा सर्वं भासयत् तिष्ठति। तस्मात् सर्वज्ञं भवति। ईश्वर चैतन्यं सर्वज्ञं भवति। तेन तत्र न मानमेयादिव्यवस्था। तस्मात् तत्र नाम ईश्वर चैतन्ये मानमेयादिव्यवस्था न अपेक्षिता।
तत्तु सर्वज्ञं तस्य ईश्वरचैतन्यस्य सर्वेऽपि विषयाः सर्वदा ज्ञाताः एव सन्ति। तत्र किञ्चित् क्वचित् कदाचित् अज्ञातम् इति नास्ति। तस्मात् ईश्वरचैतन्यविषये मानमीयादिव्यवस्था न अपेक्षिता। तर्हि कुत्र मानमीयादिव्यवस्था अपेक्षिता इति चेत् जीवे। किन्तु जीवे मानमीयादिव्यवस्था अपेक्षिता। जीवेन सर्वं सर्वदा न ज्ञायते। सर्वैः जीवैः सर्वदा सर्वं न ज्ञायते इत्यतः जीवे मानमीयादि प्रतिकर्म व्यवस्था अपेक्षिता भवति। कुतः जीवे प्रतिकर्म व्यवस्था अपेक्षिता इत्युच्यते तस्य बुद्ध्यवच्छिन्नत्वेन परिच्छिन्नत्वात्। जीवचैतन्यं बुद्ध्यवच्छिन्नं वर्तते। बुद्ध्यवच्छिन्नं नाम अंतःकरणावच्छिन्नम्। अंतःकरणावच्छिन्नं चैतन्यमेव जीवः भवति। तस्मात् जीवचैतन्यं परिच्छिन्नं भवति। तस्य सम्बन्धः सर्वेण विषयेण सह नास्ति। तस्मात् तत्र मानमीयादिव्यवस्था अपेक्षिता भवति। जीवचैतन्येन सह सर्वस्य विषयस्य सम्बन्धो नास्ति इत्यतः तत्र कस्यचित् वस्तुनः ज्ञानसिद्ध्यर्थं किञ्चित् व्यवस्था अपेक्षिता भवति। कथं किञ्चित् वस्तु ज्ञायते इत्येतत् वक्तव्यं भवति। तेन चिदभिव्यक्तियोगेन येन अंतःकरणेन यदा यत् सम्बद्धं भवति तदेव तदा तदवच्छिन्नो जीवः अनुभवतीति न सांकर्य प्रसंगः। इदानीं प्रतिकर्म व्यवस्था सामान्येन निर्दिश्यते। सामान्येन प्रतिकर्म व्यवस्था निर्देशः ततः परं विशेषेण विस्तारेण निर्दिश्यते। तेन इत्युक्ते जीवस्य उपाधिकृत असर्वसम्बन्धेन जीवस्य सर्वेण सह सम्बन्धः नास्ति। उपाधिकृतं परिच्छिन्नत्वं वर्तते इत्यनेन हेतुना येन अंतःकरणेन नाम यत् अंतःकरणं यस्य जीवस्य भवति नाम चैत्रादि जीवस्य यद् अंतःकरणं वर्तते यदा यत् सम्बद्धं भवति यदा यस्मिन् काले यत् सम्बद्धं भवति नाम यः विषयः सम्बद्धो भवति तदेव नाम तदेव वस्तु अंतःकरण सम्बद्धं वस्तु तदा तस्मिन्नेव काले तदवच्छिन्नो जीवः नाम तदंतःकरणावच्छिन्नो जीवः अनुभवति इति न सांकर्य प्रसंगः। इत्युक्ते मम यत् अंतःकरणं वर्तते मम अंतःकरणेन सह यस्मिन् काले कस्यचित् वस्तुनः सम्बन्धो भवति यथा इदानीं अस्मिन् काले मम अंतःकरणेन सह अस्य पुस्तकस्य सम्बन्धो जातः।
कथं सम्बन्धो जातः? प्रथमतः चक्षुषा सह अस्य पुस्तकस्य सम्बन्धो भवति। पुस्तकस्य चक्षुषा सह सम्बन्धो भवति। तदा चक्षुर्द्वारा मम अंतःकरणम् अनेन पुस्तकेन सह सम्बद्धं भवति। तदा मदन्तःकरणावच्छिन्नो जीवः, मम अंतःकरणे अवच्छिन्नः जीवः इत्युक्ते कः? अहम्। अहं कः? मदवच्छिन्नान्तःकरणो जीवः। नाम अस्मिन् अंतःकरणे, अस्मिन् शरीरे यत् अंतःकरणं वर्तते, तस्मिन् अंतःकरणे अवच्छिन्नं यत् चैतन्यं वर्तते, सः कश्चन जीवः। तमेव जीवम् अहम् अहमिति निर्दिशामि। प्रायः सर्वेषु व्यवहारेषु यदा अहम् अहम् इति वदामि, व्यवहरामि, तदा मया किम् उच्यते? अहम् इति किमुच्यते मया इत्युक्ते, अस्मिन् अंतःकरणे, अस्मिन् शरीरे यत् अंतःकरणं वर्तते, तदवच्छिन्नं यत् चैतन्यं जीवाख्यं वर्तते, तदेव उच्यते अहमिति। तदवच्छिन्नो जीवः नाम येन अंतःकरणेन यत् सम्बद्धम्, अनेन अंतःकरणेन इदं पुस्तकं सम्बद्धं, तदा अस्मिन् अंतःकरणे यः जीवः तिष्ठति, सः इदं पुस्तकम् अनुभवति। तदा अहं वदामि, मया पुस्तकं ज्ञातम्, अहं पुस्तकं जानामि, इदानीम् अहम् एतत् पुस्तकं जानामि इति वदामि। तस्मात् यदि एवं व्यवस्था उच्यते तर्हि सांकर्यप्रसंगः नास्ति। तत्र ज्ञानानां संकरः न भवति। संकरः इत्युक्ते मया ज्ञायमानं पुस्तकं भवद्भिरपि कुतो न ज्ञायते। यदि चैतन्यं सर्वत्र वर्तते तर्हि मया इदं यज्ञायते, यदा ज्ञायते तदा भवद्भिरपि ज्ञातव्यं भवति इत्येवं सांकर्यप्रसंगः भवति। यदा एकमेव चैतन्यं सर्वत्र व्याप्य तिष्ठति इति उच्यते, तदा ईदृशं सांकर्यं भवितुमर्हति। तस्य सांकर्यस्य परिहारार्थम् अस्माभिः वेदान्तिभिः काचित् व्यवस्था कल्पनीया भवति। सा व्यवस्था इत्थं कल्प्यते, तदा तत्र सांकर्यप्रसंगः परिहृतो भवति इत्यभिप्रायः। यदि एवं नोच्यते, मम अंतःकरणेन सम्बद्धं मया इदानीम् अनुभूयते इति नोच्यते चेत् तत्र वेदान्तिनां प्रति अयं प्रश्नः अपरिहृतो तिष्ठेत्। अपरिहृतस्तिष्ठेत्। कः प्रश्नः? यदि चैतन्यं सर्वत्र वर्तते तर्हि सर्वैः सर्वं सर्वदा कुतो न ज्ञायते इत्ययं प्रश्नः अपरिहृतस्तिष्ठति। तस्मात् तस्य परिहारार्थम् एवं व्यवस्था उपपादनीया भवति। एवमत्र प्रक्रिया इदानीं प्रतिकर्म व्यवस्था प्रक्रिया द्वारा प्रदर्श्यते। तत् प्रतिकर्म व्यवस्था कयाचित् प्रक्रियया प्रदर्श्यते। तत्र अनेकाः प्रक्रियाः सन्ति। इदानीम् आचार्यैः काचित् प्रक्रिया अनुस्रियते। यदि वेदान्तपरिभाषा इत्यादयः ग्रन्थाः परिशील्यन्ते तदा तत्र प्रक्रियाः वर्तन्ते। अत्र काचित् प्रक्रिया अभ्युपेता वर्तते आचार्यैः, ग्रन्थकृद्भिः।
जगं पातुं न प्रभवामि। तिष्ठतु। एवमत्र प्रक्रिया शरीरमध्ये स्थितः सर्वशरीरव्यापकः सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः अन्तःकरणाख्यः अविद्याविवर्तः दर्पणादिवत् अतिस्वच्छः नेत्रादिद्वारा निर्गत्य योग्यान् घटादीन् विषयान् व्याप्य तत्तदाकारो भवति द्रुतताम्रादिवत्। शरीरमध्ये स्थितः अंतःकरणाख्यः अविद्याविवर्तः। इदानीम् अंतःकरणम् एव उच्यते। अंतःकरणं कीदृशम् इति। अंतःकरणं कुत्र तिष्ठति? शरीरे तिष्ठति। अस्माकं शरीरे मम अंतःकरणं मम शरीरे तिष्ठति जीवद्दशायां। शरीरमध्ये स्थितः सर्वशरीरव्यापकः सर्वशरीरं व्याप्नोति। आनखाग्रेभ्यः सर्वशरीरं व्याप्य तिष्ठति। नाम सूक्ष्मशरीरं स्थूलशरीरं व्याप्य तिष्ठति। मनोमयकोशः विज्ञानमयकोशश्च स्थूलशरीरं व्याप्य तिष्ठति इत्येतत् तैत्तिरीयोपनिषदि स्पष्टम् अवगम्यते। सर्वशरीरव्यापकः सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः। इदम् अन्तःकरणं सूक्ष्मपञ्चभूतारब्धं भवति। सूक्ष्मभूतैः पञ्चभिः सूक्ष्मभूतैः आरब्धम् इदम् अन्तःकरणम् इत्येतदस्माभिः प्रकरणग्रन्थेषु वेदान्तसारादिषु प्रकरणग्रन्थेषु पठितं वर्तते। कैश्चित् सम्यक् पठितं वेदान्तसारः सूक्ष्मपञ्चभूतारब्धः नाम पंचभूतानां सूक्ष्मभूतानां यः सात्विकांशः वर्तते, पंचभूतानां ये सात्विकांशाः तैः इदम् अन्तःकरणम् आरब्धम् इति तत्र अभिहितं वर्तते। सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः नाम पंचभूतेषु यानि सूक्ष्माणि पंचभूतानि सन्ति तेषु किञ्चित् कश्चित् सात्विकः अंशः वर्तते, नाम सत्त्वप्रधानः अंशः वर्तते, रजः प्रधानः अंशः वर्तते, तमः प्रधानः अंशः वर्तते। एवं सूक्ष्मभूतेषु सर्वेषु अपि त्रयः अंशाः सन्ति। येषु त्रिषु अंशेषु यः तमप्रधानः अंशः, पंचानां भूतानां यः तमः प्रधानः अंशः, तस्य पंचीकरणद्वारेण तस्मात् स्थूलभूतानाम् उत्पत्तिर्भवति। तमः प्रधानादंशात् पंचीकरणद्वारा स्थूलभूतानाम् उत्पत्तिर्भवति। किन्तु ये रजः प्रधानाः अंशाः, पंचसूक्ष्मभूतानां ये रजः प्रधानाः अंशाः, तैः
किं भवति व्यस्तैः नाम एकैकेन सूक्ष्मभूतेन एकैकं कर्मेन्द्रियं भवति। एकैकेन रजः प्रधानेन सूक्ष्मभूतेन एकैकं कर्मेन्द्रियं जायते। यथा तत्र आकाशात् किंचित् कर्मेन्द्रियं जायते, वह्नेः वागिन्द्रियं जायते, एवं चिन्तयितुं शक्यते। पृथिव्याः राजसांशात् पादेन्द्रियं जायते इत्येवं तत्र क्वचित् विस्तारः वर्तते। एवं पृथिव्याः इति नास्ति प्रायः, तत्र अन्या प्रक्रिया वर्तते। वेदान्तसारे तत्सर्वं कस्मात् भूतात् किं कर्मेन्द्रियम् उद्भूतम् इत्येतत् तत्र स्पष्टम् अभिहितं वर्तते। एवं ये राजसांशाः, पंचसूक्ष्मभूतानां ये राजसांशाः, तैः मिलितैः पंचभूतानां पंचराजसांशाः मिलित्वा प्राणं जनयन्ति। तथैव पंचभूतानां ये सात्विकांशाः, तैः व्यष्टिभिः नाम एकैकेन सात्विकांशेन एकैकं ज्ञानेन्द्रियं भवति। यथा आकाशस्य सात्विकांशात् श्रोत्रेन्द्रियं भवति, वायोः सात्विकांशात् त्वगिन्द्रियं भवति, वायोः सात्विकांशात् त्वगिन्द्रियं भवति, अग्नेः सात्विकांशात् चक्षुरिन्द्रियं भवति, जलस्य सात्विकांशात् रसनेन्द्रियं भवति, पृथिव्याः सात्विकांशात् घ्राणेन्द्रियं भवति इति व्यवस्था। एवं सर्वे सात्विकांशाः मिलित्वा पंचभूतानां ये सात्विकांशाः सन्ति ते सर्वे मिलित्वा अंतःकरणं जनयन्ति इति तत्र प्रक्रिया वर्तते। तथैव इदानीम् उच्यते सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः इति। नाम ये सत्त्वप्रधानाः पञ्चभूताः, तैः आरब्धः अयम् अन्तःकरणः इति। अन्तःकरणाख्यः अयम् अन्तःकरणाख्यः अविद्याविवर्तः। अविद्यायाः विवर्तः, अत्र विवर्तः इत्यनेन परिणामः इत्येव विवक्षितम्। विवर्तः इत्युक्ते वयं प्रायः विवर्तः परिणामः इति पृथक् कुर्मः, किन्तु अत्र तथा न अभिप्रेतः। अत्र विवर्तः इत्युक्ते अविद्यापरिणामः इत्येव अर्थः। नाम अन्तःकरणस्यापि उपादानम् अविद्या एव, अविद्यापरिणामः एव अन्तःकरणम्। साक्षात् तु पंचभूतानां परिणामः, किन्तु परंपरया मूलं कारणं यद्वर्तते तत्तु अविद्या एव। तस्मात् अविद्या विवर्तः इत्युक्तः। अविद्या एव पंचभूताकारेण परिणम्यते, तेषां पंचभूतानां परिणामः एव अन्तःकरणम् इत्युक्ते परंपरया अन्तःकरणम् अपि अविद्यापरिणामो भवति, अविद्याकार्यो भवति। दर्पणादिवत् अतिस्वच्छः
इदम् अंतःकरणं दर्पणादिवत् अतिस्वच्छं भवति। अत्र सर्वत्र पुल्लिङ्गेन निर्देशः वर्तते। कुतः पुल्लिङ्गेन निर्देशः इत्युक्ते अविद्याविवर्तः इति उक्तः खलु। विवर्तः इति पुल्लिङ्गः, अंतःकरणाख्यः अविद्याविवर्तः इत्युक्तः इत्युक्तं। तस्मात् सर्वत्र पुल्लिङ्गनिर्देशो वर्तते। विवर्तः इत्यस्य विशेषणत्वेन सर्वमुक्तम्। दर्पणादिवत् अतिस्वच्छः, अंतःकरणं दर्पणादिवत् अतिस्वच्छं भवति। अतिस्वच्छं नाम सान्निध्यमात्रेण प्रतिबिम्बग्रहसमर्थः इत्यर्थः। स्वच्छः इत्यनेन किं विवक्षितम् इत्युक्ते प्रतिबिम्बग्रहणसमर्थम् इत्यर्थः। स्वच्छे प्रतिबिम्बः भवति, स्वच्छे प्रतिबिम्बग्रहणसामर्थ्यं वर्तते। अस्वच्छे प्रतिबिम्बग्रहणसामर्थ्यं नास्ति। यथा दर्पणे प्रतिबिम्बग्रहणसामर्थ्यं वर्तते, अस्मिन् वस्त्रे प्रतिबिम्बग्रहणसामर्थ्यं नास्ति। अतिस्वच्छः नाम प्रतिबिम्बग्रहणसमर्थः इत्यर्थः। इदम् अंतःकरणं यत् शरीरे तिष्ठति, शरीरे वर्तमानम् इदम् अंतःकरणं नेत्रादिद्वारा निर्गत्य, नेत्रादिद्वारा इदम् अंतःकरणं बहिः निर्गच्छति। यदा विषयग्रहणं करणीयं भवति, यदा बहिर्वर्तमानं किञ्चित् बहिर्वर्तमानः कश्चित् विषयः ज्ञातव्यो भवति, तदा इदम् अंतःकरणं नेत्रादि इन्द्रियद्वारा, पंचेन्द्रियद्वारा बहिर्गच्छति। तदा योग्यान् घटादीन् विषयान् व्याप्य बहिर्गत्वा किं भवति? योग्यान् घटादीन् विषयान् व्याप्नोति। यत् इन्द्रियैः ग्रहीतुं योग्यं भवति, तादृशान् विषयान् अंतःकरणं व्याप्नोति। योग्यान् इत्यनेन किं विवक्षितम् इत्युक्ते यत् इन्द्रियैः ग्रहीतुं योग्यं न भवति। यथा परमाणुः योग्यं न भवति। यद्यपि परमाणुः मम पुरतस्तिष्ठति, मम अग्रे परमाणुर्वर्तते, तथापि परमाणुः मया न ज्ञायते। कुतः न ज्ञायते? तस्य योग्यता नास्ति, ग्रहणयोग्यता नास्ति। तस्मात् यत् इन्द्रियैः ग्रहीतुं योग्यं वस्तु वर्तते, तादृशं वस्तु घटादीन् विषयान् योग्यान् व्याप्य अंतःकरणं व्याप्नोति। तं विषयं व्याप्नोति। व्याप्य तत्तदाकारो भवति। व्याप्य अंतःकरणम् एव तदाकारेण परिणमते। यदि अंतःकरणं घटं व्याप्नोति, तदा अंतःकरणं घटाकारेण परिणमते। तत्तदाकारो भवति। तत्र दृष्टान्तः द्रुतताम्रादिवत् यथा द्रवीभूतं ताम्रः इत्युक्ते कश्चन धातुविशेषः। द्रवीभूतः तत्र मूषापात्रे निक्षिप्तं भवति। द्रवीभूतं ताम्रं यदा प्रतिमा करणीया भवति,
केनचित् ताम्र प्रतिमा करणीया भवति तदा ताम्रं द्रवीकृत्य द्रवभावम् आपाद्य औष्ण्येन द्रवीभावम् आपाद्य तत् ताम्रं मूषापात्रे, मूषा इत्युक्ते मौल्ड् इत्यस्ति खलु, आङ्ग्लभाषया मौल्ड् इत्युच्यते, तस्मिन् निक्षिप्यते ताम्रं, द्रवीभूतम् उष्णं ताम्रं मूषापात्रे निक्षिप्यते। तथा निक्षिप्ते सति किं भवति, तत् मूषायाः आकारं प्राप्नोति। ताम्रं द्रवीभूतं ताम्रं मूषायाः आकारं प्राप्नोति, मूषापात्रस्य आकारं प्राप्नोति। तथैव अंतःकरणम् अपि यदा विषयं व्याप्नोति तदा विषयाकारतां प्राप्नोति। यदा अंतःकरणं घटं व्याप्नोति तदा तदेव अंतःकरणं घटाकारतां प्राप्नोति। तस्य च सौरालोकादिवत् झटित्येव संकोच विकासौ उपपद्येते। यदि सकृत् अंतःकरणं, अत्र प्रश्नद्वयम् आयाति, यदि किंचित् आकारं प्राप्नोति तत्र समयः अपेक्षितो भवति। यदा किंचित् वस्तु किंचित् आकारेण परिणमते तत्र झटिति प्रायः तथा न भवति। तत्र किंचित् कालम् अपेक्षितं भवति, कालव्यवधानं भवति, किन्तु अत्र तथा नास्ति। अत्र झटित्येव अस्माभिः किंचित् विषयं ज्ञायते, तस्मिन्नेव क्षणे ज्ञायते। तत् कथं भवति इति इत्यत्र दृष्टान्तमुच्यते। तस्य च नाम अंतःकरणस्य सौरालोकादिवत्, यथा सौरालोकः सूर्यस्य प्रकाशः झटिति एव संकोच विकासौ उपपद्येते। झटित्येव अंतःकरणं संकुचति, झटित्येव विकासमपि प्राप्नोति इत्येतत् अंतःकरणस्य धर्मः। झटित्येव अंतःकरणं चक्षुर्द्वारा बहिर्गत्य विषयं व्याप्तुं प्रभवति, विषयाकारं प्राप्तुं प्रभवति। झटित्येव ततः आगत्य अन्तः प्रवेष्टुमपि प्रभवति, संकोचे अपि प्रभवति। झटित्येव विषयं प्रति गच्छति, झटित्येव विषयात् पुनरागत्य संकोचं प्राप्नोति। तत् क्षिप्रं भवति, तत्र विलम्बः न अपेक्षितः, समयः न अपेक्षितः। इदानीम् अग्रे पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। नमस्ते स्वामी जी।